शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सरल संस्कृत गीताश्रवणाय सर्वेषां स्वागतम्। वयं बहुभ्यः दिनेभ्यः अनन्तरं पुनः मिलामः। प्रायः एकमासानन्तरं पुनः अस्माकं मेलनं जातम्। कस्मात् कारणात् इत्युक्ते अहम् अन्यत्र गतवान् आसम्। इदानीमपि अन्यत्र एव अस्मि। पाश्चात्यदेशे कस्मिंश्चित् पाश्चात्यदेशे एकस्मिन् प्रकोष्ठे स्थितोऽस्मि। एवमस्ति। अत एव मम नेपथ्यमपि किञ्चित् तत्र नेपथ्ये अपि परिणामः जातः। एवम् अस्माकं वयम् इदानीं किं पठामः? अष्टादशाध्यायस्य नवमश्लोकपर्यन्तं वयं पठितवन्तः। नवमश्लोकपर्यन्तं नवमश्लोकः किं वदति? तत्र राजस सात्विकत्यागः कः, राजसत्यागः कः, तामसत्यागः कः इति यत्र विषयः। त्यागः इति शब्दस्य अर्थः कः? त्यागः इत्युक्ते कर्मफलत्यागः एव। कर्मफलत्यागः एव अथवा कर्मणां त्यागः अपि अत्र अत्र परन्तु श्रीकृष्णः किं वदति? यः कर्मफलस्य त्यागी भवति स एव त्यागी इति श्रीकृष्णः स्तुत्यर्थं वदति, न तु पारमार्थिकरूपेण अपि तु स्तुत्यर्थम्। अर्थात् त्यागी इत्युक्ते कः? वस्तुतः अथवा परमार्थ दृष्ट्या परमार्थतः त्यागी इत्युक्ते सर्वकर्मसन्न्यासी ज्ञानी। यः ज्ञाननिष्ठायां भवति, सर्वदा ज्ञाननिष्ठायां भवति, स एव सर्वाणि कर्माणि त्यक्तुं शक्नोति। यः ज्ञाननिष्ठायां न भवति तस्य किं करणीयं भवति? कर्मयोगः अनुष्ठातव्यः भवति, कर्मयोगः अनुसरणीयः भवति। एवम् अष्टमश्लोके किम्? अष्टम न न्य सप्तमश्लोके किं दृष्टम्? मोहात् तस्य परित्यागः तामसः परिकीर्तितः। स्वकर्म वर्तते, नित्यं कर्म वर्तते। मोहात्, मोहवशात् इत्युक्ते मोहः इत्युक्ते किं करणीयं किं न करणीयम् इति तस्य अवगाहनं, तस्य बुद्धिः न भवति। एवं स्वकर्म अपि पापाय इति चिन्तयति, तदपि मोहः एव। एवं मोहात् स्वकर्मणः परित्यागः तामसः। दुःखम् इत्येव यत् कर्म, इदं कर्म दुःखाय भवति, दुःखकरं भवति। अहं तूष्णीं गृहे एव स्थित्वा गृहे एव स्थितः भविष्यामि इत्येवं चिन्तनम्। अथवा किमपि यत् करणीयं भवति तत् न करोति। तादृशस्त्यागः राजसत्यागः इति। अनन्तरं सात्विकत्यागः इत्युक्ते कः? सात्विकत्यागः कार्यम् इत्येव। मया एतत् करणीयमेव, एतत् नित्यकर्म मया अवश्यं करणीयमेव इति बुद्ध्या इति तस्य अवगाहनं वर्तते। अर्थात् यत्किञ्चित् श्रवणमपि कृतवान्, यत्किञ्चित् श्रवणं विना एषा बुद्धिः न भवति। श्रवणेन एव बुद्धिः वर्धते। श्रवणेन वेदान्तश्रवणम् एकत्र करणीयम्, अन्यत्र कर्मयोगः अपि करणीयः। एवमेव अन्यानि साधनान्यपि अनुष्ठेयानि भवन्ति। अन्यानि साधनानि इत्युक्ते आत्मसंयमः, ध्यानयोगः इत्यादीन्यपि युगपत् करणीयानि भवन्ति। एवं कार्यम् इत्येव बुद्ध्या यः सङ्गं त्यक्त्वा करोति, स्वकर्माणि सङ्गं त्यक्त्वा करोति, सत्यागः तादृशः त्यागः सात्विकः त्यागः इति कथ्यते इति एतावत्पर्यन्तम् अस्माभिः पठितमस्ति। सात्विकत्यागी शनैः शनैः तस्य पुरोगतिः कथं भवति? कर्मयोगमनुतिष्ठति, अर्थात् सङ्गं त्यक्त्वा नित्यकर्माणि करोति। नित्यकर्माणाम् एवम् अनुष्ठानद्वारेण तस्य चित्तशुद्धिः भवति। चित्तशुद्धिः शनैः शनैः ज्ञानप्राप्तिपर्यन्तं, ज्ञाननिष्ठापर्यन्तं नयति तम्। तदेव अस्मिन् श्लोके वदति। शङ्कराचार्याः वदन्ति तस्य चित्तम् आत्म आलोचनक्षमं भवति इति वदन्ति। अवतारिकायाम् आत्मालोचनक्षमं भवति, एवमेव आत्मज्ञान अभिमुखं भवति इति शङ्कराचार्याः वदन्ति। शनैः शनैः एवं भवति। यः कर्मयोगमनुतिष्ठति तस्य किं तत्र चित्तशुद्धिः जायते।
श्रवणमपि करोति खलु, श्रवणमपि करणीयमेव, युगपत् करणीयमेव। कर्मयोगम् इदानीं करिष्यामि, अनन्तरं कर्मयोगस्य अनन्तरं चित्तशुद्धिं प्राप्य अहं श्रवणं करिष्यामि इति न। युगपत् द्वयोः अनुसरणं करणीयम्, एवमस्ति। अत्र दशमश्लोकं पठतु श्रीनिवास। तथैवाचार्य। द्वेष्ट्यकुशलं कर्म। न द्वेष्ट्यकुशलं कर्म कुशलेनानुषज्यते। त्यागी सत्त्वसमाविष्टो मेधावी छिन्न संशयः। द्वेष्टि अकुशलं कर्म, न द्वेष्ट्यकुशलं कर्म, न द्वेष्टि अकुशलं कर्म कुशले न अनुषज्यते, न अनुषज्यते, अनुषंगं न करोति, आसक्तिं न करोति इति। त्यागी सत्त्वसमाविष्टः इति एक एव शब्दः। सत्त्वे समाविष्टः अथवा सत्त्वेन सत्य सम्यक् आविष्टः, सत्त्वेन सत्त्वगुणेन सम्यक् आविष्टः, सत्त्वसमाविष्टः, मेधावी, छिन्नसंशयः इति एक एव शब्दः। सत्त्वसमाविष्टः इति समासः, छिन्नसंशयः इति समासः। अत्र अत्र किं वर्णितं, तस्य कर्मयोगस्य अनुष्ठानं यं करोति, यः करोति तस्य शनैः शनैः किं भवति इति अत्र विषयः। शनैः शनैः किम्, तस्य वर्तनं कथं भवति। सः अकुशलं कर्म न द्वेष्टि। अकुशलं कर्म, अहम् उदाहरणतया वयं कर्मयोगे स्मः। कश्चित् कर्माणि करोति, काम्यकर्माणि करोति, तत्र तत्र द्वेषः मास्तु। काम्यं कर्म यः करोति तस्मिन् विषये द्वेषः मास्तु। पूर्वमपि अस्माभिः दृष्टं, किं तत्र न बुद्धिभेदं जनयेत् अज्ञानां कर्मसङ्गिनाम् इति। कश्चित् कर्मसङ्गी भवति, तस्य तस्य विषये तस्य बुद्धिभेदं न जनयेत्, एतत् न करणीयं न इत्येवं द्वेषबुद्ध्या त्यागः न भवति, द्वेषबुद्ध्या न भवति, परन्तु अवगाहनवशात् अस्माकं बुद्धि चिन्तन विवेकवशादेव वयं काम्यकर्माणि त्यक्तवन्तः, अत एव द्वेषः नास्ति, तद्विषये द्वेषः नास्ति। न द्वेष्टि अकुशलं कर्म। अकुशलं कर्म नाम किं, कुशलं कर्म किम्, अकुशलं कर्म किम्। पूर्वमपि कुशलः इति शब्दः अस्माभिः श्रुतः। कुत्र योगः कर्मसु कौशलम् इति प्रसिद्धं प्रसिद्धं वाक्यं वर्तते खलु। योगः कर्मसु कौशलम् इति। तत्र शङ्कराचार्यैः किमुक्तं, तद्धि कौशलम् इति एकं वाक्यं वर्तते। किं कौशलम् इत्युक्ते, कर्माणि कुर्वन्नपि कर्मफलं न प्राप्नोति तदेव कौशलम् इति तत्र शङ्कराचार्यैः उक्तं खलु। एतत् तत् कुशलं कर्म। कुशलं कर्म इत्युक्ते कर्मयोगी यत् कर्म करोति तत्तु कुशलं कर्म। परन्तु कर्मी अथवा काम्यकर्माणि यः करोति, तस्य तस्य कर्म किम्, अकुशलं कर्म। कस्मात् कारणात् इत्युक्ते, अहं काम्यकर्माणि करोमि, स्वर्गं प्राप्नुयाम्, स्वर्गं प्राप्य पुनः किञ्चित् कालं तत्र उषित्वा पुनः आगन्तव्यं भवति, पुनः जन्म स्वीकरणीयं भवति, पुनः मनुष्यजन्म वा सूकरजन्म वा किमपि जन्म स्वीकरणीयं भवति। अत एव तत्र कौशलं नास्ति, कौशलं नास्ति तत्र। किं सर्वे जनाः प्रार्थनां कुर्वन्ति, किमपि प्राप्नुवन्ति, अनन्तरं जन्म प्राप्नुवन्ति, जनन मरणचक्रे एव भ्रमन्ति। तत्र कौशलं किमपि नास्ति। अत एव तादृशं कर्म अकुशलं कर्म। परन्तु कर्मयोगी किम्, अकुशलं कर्म न द्वेष्टि। द्वेषः, रागः इत्यादि विषयेभ्यः अतीतो भवति। अत्र रामसुखदास महाशयस्य व्याख्यायाम् एतदपि लिखितमस्ति। स्वामी रामसुखदास व्याख्या वर्तते खलु, साधक सञ्जीवनी इति। तत्र तस्यां व्याख्यायां रागद्वेषयोः त्यागः अत्र अस्मिन् श्लोके विवक्षितः इति नूतनं विषयं ते प्रतिपादयन्ति अत्र। सम्यक् तत्र प्रतिपादितमस्ति। न द्वेष्टि अकुशलं कर्म। एवमेव कुशले कर्मणि न अनुषज्यते। कुशले कर्मणि इत्युक्ते एतत् नित्यकर्म इति, तत्र नित्यकर्मणि आसक्तिः अपि न भवति। नित्यकर्माणि करोति, परन्तु आसक्तिः, फलासङ्गं नास्त्येव, परन्तु तद्विषये रागः अपि नास्ति। फलासङ्गं त्यक्तवान्, परन्तु रागः भवति खलु, रागः अपि नास्ति। रागः अस्ति, तत्र द्वेषः मास्तु, अत्र रागः मास्तु इति, अस्मिन् रागः मास्तु इति।
ओ एतत् अत्यन्तं श्रेयसि श्रेयः एतत् अनुष्ठाय अहं चित्तशुद्धिं प्राप्स्यामि अथवा ज्ञाननिष्ठां प्राप्स्यामि इति तस्मिन् विषये रागः मास्तु इति एव। कुशले न अनुषज्यते त्यागी सत्त्वसमाविष्टः। सत्त्वसमाविष्टः इत्युक्ते किम्? सत्त्वगुणेन सात्विकबुद्ध्या समाविष्टः, सम्यक् आविष्टः। विषधातु आवेशः इत्युक्ते आसमन्तात् विशति इति, अस्मान् व्याप्नोति। भूताविष्टः इत्युक्ते भूतं भूतं भूतम् अस्मान् सर्वत्र व्याप्नोति इति। शङ्कराचार्यः एवमेव लिखन्ति, समाविष्टः इति शब्दस्य सम्यक् व्याप्तः इति, व्याप्तः इति ते लिखन्ति। त्यागी, त्यागी इत्युक्ते किम्? कः अत्र? गौणत्यागः, न तु पारमार्थिकत्यागः। गौणत्यागः इत्युक्ते कर्मफलसन्न्यासं कृतवान्, कर्मफलस्य त्यागः, कर्मफलं त्यक्तवान् इति कारणात् सः स्तुत्यर्थम् इति शङ्कराचार्याः तत्र व्याख्याकाराः लिखन्ति। स्तुत्यर्थम्। पारमार्थिकत्यागः अन्यः, गौणत्यागः अन्यः। गौणः इत्युक्ते अट ए लोवर् लेवल्, जस्ट् टु प्रैस् हिम्, जस्ट् टु पैट् हिम् आन् द बैक् इत्येवं गौणत्यागः इति। स्तुत्यर्थम् इत्युक्ते किं, जस्ट् टु एन्करेज् हिम् इति इत्यर्थः तत्र। त्यागी सत्त्वसमाविष्टः, सत्त्वगुणेन सम्यक् व्याप्तः, अर्थात् यानि यानि कर्माणि करोति तेषु कर्मसु सर्वेषु अपि सत्त्वबुद्धिः भवति इति। सत्त्वगुणेन समाविष्टः। यज्ञो दानं तपश्चैव पावनानि मनीषिणाम् इति वर्तते खलु। तत्रापि यत् कर्म, तत्र नित्यकर्माणि भवन्ति खलु, पञ्चमहायज्ञाः भवन्ति। तत्र तस्मिन् तेषु कर्मसु तत्र सर्वत्र सात्विकव्यवहारः वर्तते। सात्विकव्यवहारः एव वर्तते, न तु अतिरागः इति वा इत्येवं न वर्तते। अतिवर्तनं न भवति, परन्तु सात्विकबुद्ध्या कर्माणि, सर्वाणि कर्माणि करोति। सर्वत्र सात्विक अथवा सत्त्वगुणः सर्वेषु कार्येषु प्रकाशते इति वक्तुं शक्नुमः। त्यागी सत्त्वसमाविष्टः, मेधावी छिन्नसंशयः। मेधावी इति अर्थः कः? मेधा कस्य अस्ति इति मेधा, बुद्धिः धारणावती मेधा इति तत्र अमरकोशे वदन्ति खलु। एवं मेधावी इति शब्दस्य अर्थः कः? ब्रह्मास्मि इति ज्ञानमेव मेधा इति मधुसूदन सरस्वती महाशयाः लिखन्ति। ब्रह्मास्मि इति भावना एव मेधा इति। एवं स्थिरबुद्धिः, स्थिरबुद्धिः इति। छिन्नसंशयः, छिन्नाः संशयाः यस्य सः छिन्नसंशयः इति। छिन्नाः सर्वे संशयाः यस्य सः छिन्नसंशयः। अस्माकं संशयाः कदा छिन्नाः भवन्ति इत्युक्ते, मुण्डकोपनिषद्वाक्यं मधुसूदनाचार्यैः तत्र उदाहृतम्। मुण्डकोपनिषदि एकः मन्त्रः वर्तते। भिद्यते हृदयग्रन्थिः छिद्यन्ते छिन्नसंशयाः इति तत्र मन्त्रः वर्तते। भिद्यते हृदये ग्रन्थयः ये भवन्ति। ग्रन्थयः इत्युक्ते अस्माकं संशयाः एव। भिद्यन्ते, सर्वे भिद्यन्ते एव। हृदयग्रन्थिः छिद्यन्ते छिद्यन्ते सर्वसंशयाः, सर्वे संशयाः छिद्यन्ते, छिन्नाः भवन्ति। कदा भवति एवं? क्षीयन्ते चास्य कर्माणि, तस्य कर्माणि अपि, सर्वाणि कर्माणि अपि क्षीयन्ते तस्मिन् दृष्टे परावरे। तस्मिन् परावरे दृष्टे सति। तस्मिन् परावरे इत्युक्ते परमात्मा, आत्मप्राप्तिः अथवा ब्रह्मात्मैकज्ञानं यदा प्राप्यते तदानीं तस्य सर्वाणि कर्माणि क्षीयन्ते इति यत्र विषयः। सर्वाणि कर्माणि क्षीयन्ते, तस्य सर्वाणि तत्र सर्वे संशयाः छिन्नाः भवन्ति। एवमेव तस्य हृदयग्रन्थिः भिद्यते इति तत्र मुण्डकोपनिषद्वाक्यं तत्र उदाहृतमस्ति। छिन्नसंशयः इति मुण्डकोपनिषदः एव शब्दः। मेधावी छिन्नसंशयः अर्थात् सात्विक त्यागस्य फलं क्रमेण एवं भवति इति। सात्विक झटिति पूर्णं कर्मयोगानुष्ठानानन्तरमेव एवं न भवति। कर्मयोगानुष्ठानेन साकं श्रवणादिकमपि करणीयं। तस्य शनैः एवं भवति इति तस्य फलमुक्तं। तत् कर्मयोगमनुष्ठाय अनुतिष्ठति तस्य फलं किं भवति इति उक्तम्।
अनन्तरश्लोके किं तद्विपरीतेन तद्विपरीतेन यः देहाभिमानवान् भवति देहाभिमानः इत्युक्ते शरीरेन्द्रियसङ्घातः एव अहम् इति तस्य यस्य बुद्धिः वर्तते देहाभिमानवान् भवति तस्य स्थितिः अहं करोमि अहं कर्ता इति मन्यते तस्य किं भवति इति अनन्तरश्लोके अस्ति अर्थात् 11 श्लोके श्रीनिवास कृपया पठतु तथैव आचार्य। न हि देहभृता शक्यं त्यक्तुं कर्माण्यशेषतः यस्तु कर्मफलत्यागी सत्यागीत्यभिधीयते। न हि देहभृता शक्यं त्यक्तुं कर्माणि अशेषतः यः तु कर्मफलत्यागी इति एक एव शब्दः कर्मफलत्यागी सः त्यागी इति अभिधीयते इति देहभृता कर्माणि अशेषतः त्यक्तुं न शक्यम् इति अत्र वाक्यं प्रथमं वाक्यं देहभृतः देहभृता सर्वाणि कर्माणि त्यक्तुम् अशक्यम् इति देहभृता इति शब्दस्य अर्थः कः देहं बिभर्ति इति देहभृत् अयं देहः एव अयम् अहम् इति चिन्तयति देहभृत् देहं बिभर्ति इति देहभृत् ही स्टिक्स् आन् होल्ड्स् आन् टु द बाडी इति देहभृत देहभृत् शब्दस्य तृतीय एकवचनं देहभृता तेन देहभृता इत्युक्ते यः शरीरेन्द्रियसङ्घातेन सह तादात्म्यं वहति तेन इति यः इन्द्रिये अत्र शरीरेण सह तादात्म्यं यः वहति स तेन तेन कर्माणि त्यक्तुं न शक्यन्ते सः कर्माणि करोति एव कर्मत्यागः अशक्यः भवति न हि देहभृता इति अहं कर्ता इति भावयति अहं ब्राह्मणः तत्र कीदृश अहं ब्राह्मणः अहम् एवम् अहम् अस्मि अहं पण्डितः अहं मूर्खः इति न कश्चित् चिन्तयति अहम् एवम् अस्मि इति इत्येवं चिन्तयन्ति खलु तत् एवं देहभृता न शक्यं त्यक्तुं तस्य कर्मफलस्य त्यागः अशक्यः भवति एवमेव त्यक्तुं कर्माणि अशेषतः इत्युक्ते निःशेषेण इति शेषं विना अर्थात् तस्य कर्मानुष्ठाने एव अधिकारः इति यः देहभृत् भवति तस्य सः कर्माणि त्यजति चेत् सः मूर्खः एव तामसत्यागः भवति अत एव न कर्माणि न शक्यं कर्मानुष्ठाने एव तस्य अधिकारः वर्तते कर्माणि इत्युक्ते यज्ञयागादिकर्माणि करोति अस्माकं किं कर्मठः भवन्ति कर्मठः इति अत्र नेगेटिव् अर्थेन न स्वीकरोतु परन्तु कर्मसु निष्ठाः भवन्ति अस्माकं पण्डिताः याजिनः वयं अस्माकं परितः पश्यामः खलु अनेके याजिनः सन्ति ओ अहं सोमयाजी अहं यज्ञं कृतवान् अस्मि इति इत्येवं वदन्ति खलु तादृशाः जनाः ते सर्वे अपि कर्मफलं त्यक्तुं न न शक्नुवन्ति कस्मात् कारणात् इत्युक्ते देहाभिमानत्वात् अहं कर्ता इति वर्तते अहं एतावत् पुण्यं प्राप्तवान् इत्येवं तेषां चिन्तनं भवति त्यक्तुं कर्माणि अशेषतः न केवलं तत् शरीरनिर्वहणार्थमपि कर्म करणीयं भवति यद्यपि कर्म त्यक्तुमिच्छति तथापि स तु ज्ञानी नास्ति अज्ञानी एव परन्तु कर्माणि त्यजति इत्युक्ते यज्ञः दानं तपः इत्यादीनि कर्माणि त्यजति मोहवशात् त्यजति परन्तु कानिचन कर्माणि एतादृशानि भवन्ति त्यक्तुं न शक्यन्ते सः शक्तो भवति कानि तानि कर्माणि इत्युक्ते निर्वहणार्थं यानि कर्माणि करणीयानि भवन्ति भोजनं करणीयं पुण्यानि कुत्रचित् गत्वा किमपि कार्यं करणीयम् एवं भवति खलु तानि कर्माणि करोति एव परन्तु यः कर्मफलत्यागी यस्तु कर्मफलत्यागी इत्यत्र शङ्कराचार्यः त्रीणि विशेषणानि ददति तत्र शङ्कराचार्याणां भाष्ये न हि देहभृता देहं बिभर्ति इति देहभृत् देहात्माभिमानवान्
यस्तु कर्मफलत्यागी यस्तु अधिकृतः नित्यानि कर्माणि कुर्वन् कर्मफलत्यागी ये कर्मफल अभिसन्धिमात्र सन्यासी इति अर्थात् यः अज्ञानी भवति ज्ञाननिष्ठायां नास्ति परन्तु कर्मणि अधिकृतः इत्युक्ते कर्मकरणे तस्य अधिकारः वर्तते अधिकारः इत्युक्ते रेस्पान्सिबिलिटी न केवलम् एलिजिबिलिटी अपि तु रेस्पान्सिबिलिटी कर्म करणीयं तस्य विधिः कर्माणि कर्म आचरणं तस्य विधिः भवति इति यस्तु कर्मफलत्यागी कर्माणि कुर्वन्नपि कर्माणि नित्यकर्माणि कुर्वन् कर्मफलं त्यजति यः यः तु इत्युक्ते पूर्वोक्तविपरीतेन मूर्खः देहभृत् भवति परन्तु यः कर्मफलत्यागी भवति सः त्यागी इति अभिधीयते स्तुत्यर्थम् इति शङ्कराचार्याः पुनः अपि वदन्ति स्तुत्यर्थमेव इति सः त्यागी इति भवति इति कर्मी सन् अपि इति स्तुत्यभिप्रायेण इति ते वदन्ति अर्थात् इन् आर्डर् टु एन्करेज् इति उक्तं खलु मया एवं स्तुत्यर्थमेव देहाभिमानशून्यः देहाभिमानशून्यः विवेकवैराग्यसम्पन्नः एव सर्वाणि कर्माणि त्यक्तुं शक्नोति इति अभिप्रायः यस्य देहाभिमानः भवति देहाभिमानः यस्य भवति सः सर्वाणि कर्माणि त्यक्तुं न शक्नोति यः विवेकसम्पन्नः भवति आत्मानात्मविवेकसम्पन्नः भवति एवमेव देहाभिमानशून्यः भवति स एव कर्माणि त्यक्तुं प्रभवति अथवा शक्नोति इति अत्र विषयः अनन्तरश्लोकं पठामः समयः वर्तते द्वादशश्लोकः श्लोकं पठतु श्रीनिवास तथैवाचार्य अनिष्टमिष्टं मिश्रं च त्रिविधं कर्मणः फलम् भवत्यत्यागिनां प्रेत्य न तु संन्यासिनां क्वचित् इष्टम् इष्टं मिश्रं च त्रिविधं कर्मणः फलं भवति अत्यागिनां प्रेत्य न तु सन्यासिनां क्वचित् सुलभः शब्दः अनिष्टं न इष्टम् अनिष्टम् अत्र कर्मणः फलं त्रिविधं भवति इति प्रथमं वाक्यं सर्वेषां कर्मणां फलं त्रिविधं भवति अर्थात् कस्य विषयः त्यागिनाम् अत्यागिनां विषये यः कर्मफलत्यागी भवति तस्य विषये फलं न भवति अत्र अत्यागी यः भवति अत्यागिनां विषये किं भवति त्यागिनां विषये किं भवति इति अस्मिन् श्लोके विषयः प्रथमम् अत्यागिनां विषये किम् अस्ति का स्थितिः इति अत्र विषयः उक्तः किं कर्मणः फलं त्रिविधं भवति त्रिविधम् इत्युक्ते कीदृशं त्रिविधम् इत्युक्ते अनिष्टम् इष्टं मिश्रं च अनिष्टं न इष्टम् अर्थात् किमपि कर्म करोमि तस्य फलं मम इष्टं न भवति किमपि तिर्यक् जन्म प्राप्तं भवति अन्यत् किमपि दुष्टं जन्म प्राप्तं भवति एवम् अनिष्टं फलं भवति फलम् अनन्तरं च इष्टम् इष्टमित्युक्ते किम् स्वर्गप्राप्तिः वा धनप्राप्तिः वा किमपि राज्यप्राप्तिः वा एतादृशं फलम् इष्टं फलम् अनिष्टं फलम् इस् समथिङ्ग् विच् इस् डिसैर्ड् इष्टम् इस् समथिङ्ग् विच् इस् नाट् डिसैर्ड् इस् अनिष्टम् डिसैर्ड् इस् इष्टम् एवम् इष्टं च स्वर्गादिप्राप्तिः राज्यप्राप्तिः धनप्राप्तिः इत्यादीनि एवं मिश्रं च मिश्रं मिक्स्ड् मनुष्यजन्म मनुष्यजन्मनि एव सर्वत्र मिश्रमफलं भवति खलु इदमिदानीमेव अस्माभिः दृष्टम् अस्माकम् एलेक्षन्स् निर्वाचनेषु किं जातं सर्वकारः कस्यचित् यस्य अधिकारः आसीत् अधिकारं प्राप्तवन्तः ते परन्तु अधिकारं प्राप्यापि किमपि शत्रोः अपि बलं तत्र प्रवृद्धमस्ति एतावत्पर्यन्तम् एते जनाः ये सर्वकारे आसन् तेषां शक्तिः आसीत् तेषां सर्वाधिकारः आसीत् इदानीं किं जातं ते अधिकारं प्राप्तवन्तः यद्यपि अधिकारं प्राप्तवन्तः परन्तु शत्रोः बलमपि प्रवृद्धम् अस्ति अत एव तेषां चिन्ता वर्तते मनसि दुःखः अपि वर्तते एवं मिश्रं फलं भ्रष्टाः युगपत् तत्र शोकः अपि वर्तते किञ्चित् हर्षः किञ्चित् शोकः द्वयोः मेलनम् इदानीं दृश्यते तत्र अस्माकं सर्वकारस्य एवं मिश्रं फलम् एवं भवति सर्वेषाम् अस्माकं सर्वेषामपि एवमेव भवति
एवं मनुष्यजन्म प्राप्तिः मनुष्यजन्मनि सुखं दुःखम् इत्यादि सर्वाणि इत्यादीनि सर्वाणि भवन्ति खलु। एवं मिश्रञ्च त्रिविधं कर्मणः फलं कर्म कर्म इत्युक्ते धर्माधर्मलक्षणस्य इति भाष्ये वर्तते धर्माधर्मलक्षणस्य कर्मणः एवं फलं भवति। फलम् इति शब्दस्यापि शङ्कराचार्याः तत्र व्याख्यानं कुर्वन्ति। फल्गुतया लीयते अदर्शनं गच्छति इति नाशनं गच्छति इति फलम् इति ते लिखन्ति अल्प फल्गुतया लयम् अदर्शनं गच्छति इति फलम् इति तत्र फलशब्दस्य निर्वचनं। फल्गु इत्युक्ते अत्यन्तम् अल्पं तुच्छं फलं। यद्यपि स्वर्गप्राप्तिः मोक्षप्राप्तेः मोक्षस्य अपेक्षया स्वर्गप्राप्तिः अत्यन्तं तुच्छम् अल्पमेव। मोक्षप्राप्ति इत्युक्ते तत्र जननमरणचक्रात् विमुक्तिः एव। तत्र तदपेक्षया स्वर्गप्राप्तिः इत्युक्ते स्वर्गप्राप्तेः अनन्तरं पुनः आगन्तव्यं भवति इत्येतदस्ति खलु। अतः स्वर्गप्राप्तिः इति तुच्छं फलमेव। अत एव फलं सर्वेषां कर्मणां फलं तुच्छमेव भवति इति अर्थः। सर्वेषां कर्मणां फलं यद्यपि यज्ञं करोतु अथवा किमपि अन्यत् दानं करोतु किमपि कर्म करोतु तस्य फलं तस्य कर्मणः फलं तुच्छमेव भवति इति अल्पमेव भवति। फल्गुतया लीयते लीयते इत्युक्ते अदर्शनं गच्छति इति अल्पत्वात्। फल्गुतया इत्युक्ते फल्गुता फल्गु इत्युक्ते अल्पं फल्गुता इति नौन् अल्पता अल्पत्वम् इति अल्पत्वात् अल्पत्वात् किं फल्गुतया अल्पत्वात् अदर्शनम् अदर्शनं गच्छति इति त्रिविधं कर्मणः फलं भवति अत्यागिनाम्। एतत् किम् अत्यागिनां विषये ये जनाः फलत्यागं न कुर्वन्ति तेषां भवति। अत्यागिनां प्रेत्य प्रेत्य इत्युक्ते मरणानन्तरं शरीरपातानन्तरम् अपरमार्थसन्न्यासिनामपि अत्र शङ्कराचार्याः त्रीणि विशेषणानि अत्र अस्मिन् अत्यागी इत्यत्र त्रिविधाः अत्यागिनः शङ्कराचार्यैः उक्ताः। भाष्यं पश्यामः। त्रिविधाः सन्न्यासिनः अत्यागिनः न तु सन्न्यासिनः अनिष्टमिष्टं मिश्रञ्च न तु सन्न्यासिनां परमार्थसन्न्यासिनां तत्र अत्यागिनाम् इत्यत्र शङ्कराचार्याः त्रीणि विशेषणानि ददति। अज्ञानाम् एकः अज्ञः अज्ञः इत्युक्ते अज्ञानी सः कर्माणि करोति। अनन्तरं च कर्मिणाम् अपरमार्थसन्न्यासिनाम् इति अज्ञानाम् इत्युक्ते निषिद्धकर्माणि अपि करोति सः अज्ञानां कर्मिणाम् इति द्वयोः किम् अज्ञानी इत्युक्ते निषिद्धकर्माणि अपि करोति कर्मिणः इत्युक्ते शास्त्रीयकर्माणि करोति फलं न त्यजति एवम्। अनन्तरं च अपरमार्थसन्न्यासी इत्युक्ते कः अपरमार्थसन्न्यासी परमार्थसन्न्यासी इति पञ्चमाध्याये अस्माभिः दृष्टम्। अपरमार्थसन्न्यासी इत्युक्ते विविदिषासन्न्यासी विविदिषासन्न्यासी भवति ब्रह्मज्ञानप्राप्त्यर्थं सन्न्यासं स्वीकरोति परन्तु ज्ञाननिष्ठा न प्राप्ता तस्य एवं पुनः पुनः जन्म प्राप्नोति एव तस्य किं फलं भवति किमपि उत्तमं फलमेव भवति तस्य परन्तु फलं फल्गुतया लीयते इति अनिष्टमिष्टं मिश्रञ्च त्रिविधं कर्मणः फलं भवति अत्यागिनाम् एवं त्रिविधं कर्म फलं भवति। कीदृशानां जनानाम् इत्युक्ते एकः अज्ञानी दुष्टकर्माण्यपि करोति अन्यः कर्मी कर्मी भवति अन्यः किम् अपरमार्थसन्न्यासी भवति। एते त्रयः अपि फलं प्राप्नुवन्ति इति केवलं कर्मयोगी फलं न प्राप्नोति। अनन्तु न तु सन्न्यासिनां क्वचित् सन्न्यासिनां तत्र शङ्कराचार्याः केवलं ज्ञाननिष्ठानाम् इति लिखन्ति न तु सन्न्यासिनां क्वचित् कदापि सन्न्यासिनाम् एवं फलं न भवति सन्न्यासिनां कस्मात् कारणात् तस्य अविद्या निर्मूलिता इति अविद्या निर्गता चित्तशुद्धिं प्राप्य श्रवणादिकं कृतवान् अत एव अविद्या निर्गता अत एव सर्वाणि कर्माण्यपि क्षीयन्ते यथा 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 अस्माभिः इदानीं पूर्वश्लोके दृष्टं सर्वाणि कर्माणि क्षीयन्ते तस्य कर्माणि तस्मिन् दृष्टे परावरे इति एवं
सर्वकर्मनाशः ज्ञानिनां फलं भवति इति। अत्र अत्र विषयः त्यागिनां विषये किं फलं किम्, अत्यागिनां विषये फलं किम्। अत्यागिनः त्रिविधाः भवन्ति। कश्चित् दुष्टकर्माण्यपि करोति, कश्चित् काम्यकर्माणि करोति, परन्तु फलाभिसन्धि सहितः फलाभिसन्धियुक्तः अथवा फलाभिसन्धिसहितः कर्माणि करोति। एवमेव विविदिषा सन्न्यासी ज्ञाननिष्ठां न प्राप्तवान्, तस्य फलं भवति, त्रिविधं फलं भवति। एवं, परन्तु सन्न्यासिनां केवलज्ञाननिष्ठानां न भवति इति। एवम्, अत्र तत्र विरमामः, तत्र समयः अपि जातः। पुनः श्वः श्वः अस्मिन्नेव समये मेलिष्यामः। तत्र किमपि कश्चित् संशयः वर्तते वा? धन्यवादः आचार्य। संशयः नास्ति आचार्य। तर्हि तत्र विरमामः। हरिः ओम् तत्सत्।